नमस्कारः स्नातकोत्तर पाठ्यक्रमान्तर्गतस्य ज्योतिषशास्त्रस्य अद्यतनीय कक्षायां भवतां समेषामपि ज्योतिर्विदुषां हार्दं स्वागतम् अहं करोमि। अद्यतनीय कक्षायां वयं सूर्यसिद्धान्त उत्तरार्धस्य 23तमः पाठः यः वर्तते कालांशानयनम् इत्यस्मिन् विषये चर्चां करिष्यामः। भो मित्राणि छात्रा च, यथा वयं सर्वे जानीमः यत् कस्यापि पाठस्य रचना तु किमप्युद्देश्यं मनसि अवधार्य एव जायते। अतः अस्य पाठस्य अध्ययनेन को लाभः भविष्यति, अस्य मूले कानि उद्देश्यानि सन्ति, तत्र यानि उद्देश्यानि अस्य पाठस्य निर्माणमूले सन्ति तान्यत्र मया भवतां पुरतः उपस्थाप्यन्ते। तत्र सर्वप्रथमं तु अस्य पाठस्य अध्ययनेन छात्राः ग्रहाणाम् उदयास्त साधने कालांशानां या भूमिका वर्तते तां भूमिकां ज्ञास्यन्ति। अर्थात् ग्रहाणाम् उदयः अस्तमनं च जायते आकाशे, तर्हि तत्र उदयास्तमनमपि द्विविधं भवति। तत्र उदयास्त साधने कथम् उदयास्त साधनं कर्तव्यं, तत्र यः विधिः वर्तते उदयास्त साधनस्य, तस्मिन् विधौ कालांशानां का भूमिका वर्तते, कालांशानां कुत्र प्रयोगः कर्तव्यः, का आवश्यकता वर्तते कालांशसाधनस्य, इत्येतस्मिन् विषये छात्राः अस्य पाठस्य अध्ययनेन प्रवीणाः भविष्यन्ति। एवमेव विभिन्न आचार्याणां मते कालांशज्ञानं कथं कर्तव्यं, तत्र भिन्नभिन्न आचार्याणां कानि मतानि सन्ति कालांशसाधनविषये, कालांशमानानि च आचार्यानुरोधेन भिन्नभिन्नानि पठितानि सन्ति अस्माकं शास्त्रे, तर्हि तत्र विभिन्नानाम् आचार्याणां मतेन कालांशानां कानि मानानि सन्ति तथा च तेषां विषये सम्यक्तया ज्ञानं छात्रेभ्यः अस्य पाठस्य अध्ययनेन सरलतया भविष्यति। तथा च ग्रहाणाम् उदयास्तसाधने दृक्कर्मसंस्कारस्यापि ज्ञानं भविष्यति। यतोहि ग्रहस्पष्टीकरणप्रसङ्गे, ग्रहसाधनप्रसङ्गे ग्रहेषु विभिन्नाः संस्काराः भविष्यन्ति, तेष्वेव एकः संस्कारः वर्तते दृक्कर्माख्यः संस्कारः। तर्हि ग्रहाणाम् उदयास्तसाधनप्रसङ्गे अस्य संस्कारस्य का आवश्यकता वर्तते, किमर्थम् उदयास्तसंस्कारस्य आवश्यकता भवति, तत्र कथं च अस्य साधनं कर्तव्यं, किं भवति उदयान्तरसाधनं दृक्कर्मसाधनम् इत्यस्मिन् विषये छात्राः अस्य पाठस्य अध्ययनेन प्रवीणाः भविष्यन्ति। तथा च क्षितिजे ग्रहबिम्बोदयदर्शनकालज्ञानार्थं प्रयुक्तविधीनां ज्ञानमपि छात्रेभ्यः भविष्यति। तत्र के विधयः सन्ति ग्रहबिम्ब उदयदर्शनकालज्ञानार्थं, तेषां विधीनाम् अपि ज्ञानमस्य पाठस्य अध्ययनेन सम्यक्तया भविष्यति। तथा च अभीष्टकाले ग्रहोदयास्तज्ञानेऽपि छात्राः दक्षाः भविष्यन्ति, कथम् अभीष्टकालिकग्रहसाधनं कर्तव्यं, ग्रह उदयास्तज्ञानं कथं कर्तव्यं, कदा ग्रहस्य उदयः कदा च अस्तमनं भविष्यति, इष्टकालाभिप्रायेण तस्य ज्ञानं साधनं च कथं कर्तव्यम् इत्येतस्मिन् विषये छात्राः अस्य पाठस्य अध्ययनेन पटवः भविष्यन्ति। तथा च क्षेत्रानुरोधेन भगोले ग्रहाणाम् उदयास्तकालज्ञानविधौ अपि छात्राः दक्षाः भविष्यन्ति। अर्थात् क्षेत्रभङ्गनिर्माणेन, क्षेत्रमाध्यमेन भगोलेस्मिन् ग्रहाणाम् उदयास्तकालज्ञानस्य कः विधिः वर्तते, कथं संस्कारः कर्तव्यः ग्रहेषु इत्येतस्मिन् विषये गणितीयविधावपि ग्रहाः छात्राः प्रवीणाः भविष्यन्ति अस्य पाठस्य अध्ययनेन। भो मित्राणि, अस्माकं ज्योतिर्विद्भिः खस्थः सूर्य एव तेजसां गोलकः उक्तः। प्राचीनमताभिप्रायेण ये अस्माकं ज्योतिर्विदुष विद्वांसः सन्ति तेषां मते यः खस्थः सूर्यः आदित्यः वर्तते, तेजसां गोलकः सूर्यः, स एव समेषामपि ग्रहाणां प्रकाशकारकः। अस्माकं ज्योतिषशास्त्रेऽस्मिन् प्राचीनाचार्याणां मतानुसारेण खस्थः सूर्य एव समेषामपि तेजसां गोलकः कथितः। किं वा अन्यग्रहनक्षत्रग्रहादिषु जलाधिक्यात् तेऽम्बुगोलाः कथिताः, ते च
अन्येपि ग्रहाः संलग्न सूर्यकिरणवशादेव प्रकाशिताः भवन्ति। तेषां यावन्मिते भागे रविकिरणाः संलग्नाः भवन्ति तावान्मितः एव भागः उज्ज्वलः पुनः रविकिरणानां विरुद्धदिशि रविकिरणगमनाभावात् तत्र प्रकाशाभावश्च जायते। विषयेऽस्मिन् सिद्धान्ततत्त्वविवेककारेण कमलाकरेण बिम्बाधिकारे कथितं यत् तेजसां गोलकः सूर्यो ग्रहक्षाण्यम्बुगोलकाः प्रभावन्तो हि दृश्यन्ते सूर्यरश्मिप्रदीपिताः। अतः ग्रहर्क्षाणां ग्रहाणां नक्षत्राणां कथम् उदयत्वम् उत दृश्यत्वं कथं चास्तत्वम् अथवा अदृश्यत्वं भवति इत्यत्र विवेचनीयांशः। तत्र ग्रहाणाम् उदयास्तं त्रिविधं भवति मुख्यरूपेण। ग्रहाणाम् उदयास्तं तत्र सर्वप्रथमं तु क्षितिजानुरोधेन ग्रहोदयास्तं भवति, तथा च ज्योतिर्दृग्दोषानुरोधेन ग्रहाणाम् उदयास्तम्, एवमेव कालांशानुरोधेनापि ग्रहाणाम् उदयास्तं जायते। एतेषु त्रिषु अपि अस्माभिः ग्रहाणाम् उदयास्तज्ञानार्थं कालांशाः कथं कारणत्वेन भवन्ति अत्र विचारणीयः वर्तते पाठेऽस्मिन्। तत्र सूर्यसामीप्यवशात् यैः अंशैः ग्रहः बिम्बानि असङ्गतानि अस्तङ्गतानि यद्वा सूर्यसान्निध्यवशात् अस्तङ्गतानि तानि बिम्बानि गत्यन्तरस्य वृद्ध्या येन कालेन च पुनरुद्गच्छन्ति तत्कालसम्बन्धिनः ये अंशाः सन्ति ते एव अंशाः कालांशाः इति कथ्यन्ते। तत्र सूर्यसान्निध्यवशात् कालांशाल्पान्तरैः ग्रहबिम्बानां यल्लुप्तत्वं जायते तदेव तेषाम् अस्तत्वं, तथा च कालांशाधिकान्तरे च बिम्बस्य यद्दर्शनं जायते आकाशे तदेव तस्य उदयत्वम् इति सामान्यरूपेण परिभाषा अस्तस्य उदयस्य च। अतः पूर्वस्यां दिशि प्रतीच्यां वा सूर्याद्यावानन्तरितः ग्रहः दृश्यताम् अदृश्यतां वा गच्छति तावन्तः तस्य कालांशाः भवन्ति। वस्तुतः पूर्वाभिमुखाः पूर्वाभिमुखगतिकाः भवन्ति ग्रहाः, परन्तु प्रवाहवायुना तेषां प्रतीच्यामपि गमनं जायते। अतः दैनिकोदयास्तानन्तरं तद् इतरं वर्तते इदम् उदयान्तरं कालांशाभिप्रायिकं। ते च प्रतीच्यां सूर्यास्तानन्तरं यावता कालेन ग्रहबिम्बम् अस्तक्षितिजमेति वा पूर्वस्यां दिशि ग्रहबिम्बोदयदर्शनात् यावता कालेन रविरुदेति तत्कालस्य ये अंशाः सन्ति तस्य ग्रहस्य ते कालांशाः कथ्यन्ते। अतः एतदर्थं सूर्यसिद्धान्तेऽस्मिन् वर्णितमपि अस्ति यत् अथोदयास्तमययोः परिज्ञानं प्रकीर्त्यते दिवाकरकराक्रान्तमूर्तीनाम् अल्पतेजसाम्। अर्थात् दिवाकरकराक्रान्तमूर्तीनां दिवाकरस्य सूर्यस्य ये किरणैः आक्रान्ताः नाम पिहिताः मूर्तयः येषां सन्ति तेषां दिवाकरकराक्रान्तानां सूर्यकिरणनिकरपिहितबिम्बानाम् अल्पतेजसाम् ईषद्रश्मिवतां चन्द्रादिग्रहाणां वृक्षाणां च उदयास्तमययोः परिज्ञानम् इदानीं प्रकीर्त्यते। तत्रापि वस्तुतः सर्वेषामपि ग्रहबिम्बानां प्रमाणं सूर्यात् तेषाम् अन्तरं स्वस्वकक्षायां स्थितानां तेषां भूकेन्द्राच्चान्तरं भिन्नं भिन्नं भवति। अत एव सर्वेषां ग्रहाणां कालांशाः अपि विभिन्नाः भवन्ति। अस्माकं ज्योतिर्विद्भिः प्रत्येकग्रहेण सह निरन्तरं तस्य वेधं विधाय सूर्यस्य सान्निध्यवशात् यदा तस्य अदर्शनं दृष्टम् अथ च पुनः यदा तस्य दर्शनं तैः कृतं तत्कालस्यार्धं विधाय तद्गत्यानुपातेन ग्रहाणां समेषामपि कालांशाः स्वकीयग्रन्थे प्रसादिताः। अत्र कालांशविषये सर्वप्रथमं तु आवश्यकं वर्तते यत् कालांशपदेन को अर्थः वर्तते। कालांशपदेन तत्र कालसम्बन्धिनः ये अंशाः सन्ति ते एव कालांशाः। तत्र नियतकालांशान्तरात् ग्रहोदयास्तौ भवतः, तथा च एवमेव प्रकारेण
वक्रगतिकाः अपि भवन्ति ग्रहाः, मार्गगतिकाः अपि भवन्ति, कालांशानुरोधेन तत्र परिवर्तनं जायते गत्यानुरोधेनापि। अतः गतेः ज्ञानमपि आवश्यकं वर्तते। तत्र गतिज्ञानप्रसङ्गे ग्रहाणाम् अष्टधा गतिः शास्त्रेस्मिन् उक्ता वर्तते। यथा वक्रातिवक्रा विकला, मन्दा मन्दतरा समा, तथा शीघ्रतरा शीघ्रा ग्रहाणाम् अष्टधा गतिः। तत्र स्वाभाविकगतितः भिन्नदिक्चलनमेव वक्रगतिः। अर्थात् यदा विपरीतचलनं ग्रहाणां भवति, ग्रहाः पूर्वाभिमुखगतिकाः सन्ति, परन्तु यदा विपरीतदिशि ग्रहाः स्वकीयसा स्वाभाविकगत्या चलन्ति, तदा तेषां वक्रगतिः भवति, तेषां तदा ते ग्रहाः वक्रगतिकाः इति कथ्यन्ते। एवमेव दृक्कर्मविषयेपि चर्चा जाता। तर्हि दृक्कर्म नाम किम्? वस्तुतः शाब्दिक व्युत्पत्त्या तु दृशः कर्म दृक्कर्म इति। अर्थात् उदयास्तसमये ग्रहोदयास्तकाले क्षितिजे ग्रहबिम्बज्ञानार्थं दृक्कर्मसंस्कारः अस्माभिः क्रियते ग्रहस्पष्टीकरणप्रसङ्गे। दृक्कर्मापि आयनाक्षभेदाभ्यां द्विविधं भवति। इदानीं वृत्तचित्रमाध्यमेन विषयेऽस्मिन् प्रदर्शितमपि वर्तते सर्वं। यत् अत्र सर्वोपरि भकक्षा वर्तते क्षेत्रेऽस्मिन्, अधोधः क्रमेण भूकक्षा ग्रहकक्षा च वर्तते। अत्र यदा कश्चन ग्रहः स्वकीयकक्षायां कबिन्दुगतः भवति, तदा भूस्थितैः जनैः सह च ग्रहः भकक्षायाम् एक इति बिन्दौ दृश्यते। एवमेव अग्रेपि यदा ख ग घ च ज झ बिन्दुषु स्वकक्षायां स्वकीयमार्गगत्या गच्छन् ग्रहः जायते, तदा क्रमशः भकक्षायां भूस्थितैः जनैः द्वे त्रीणि चत्वारि पञ्च षट् सप्त इति स्थानेषु तस्य स्थितिः दृश्यते नक्षत्रकक्षायां। परञ्चात्र अवधेयोऽयम् अंशः वर्तते यत् यदा ग्रहः क्रमशः झ बिन्दुतः अग्रे सरति, त थ द ध क बिन्दुषु यदा ग्रहः भवति, तदा भूस्थितैः नरैः भगोले क्रमशः सप्त षट् पञ्च चत्वारि त्रीणि द्वे एकं स्थानेषु वक्रगतिरिव दृश्यते। अर्थात् एवं प्रतीयते यत् ग्रहः वक्रगतिकः सञ्जातः। अस्तु, वक्रमार्गगत्या अनन्तरम् इदानीं कालांशविचारे ग्रहाणाम् उदयास्तविचारः मया प्रस्तूयते। अत्र भूस्थानात् र बिन्दु केन्द्रगतं सूत्रं, यत्र भकक्षायां लगति तत्र र इति रविबिम्बम् अचलं भूवासिभिः दृश्यते। तत्र यदा ग्रहः स्वकक्षायां क ख स्थानयोः गतो भवति, तदा भूगोले एकं द्वे स्थानगतत्वात् सूर्येण सह अन्तरस्यापि बाहुल्यात् ग्रहबिम्बं विपुलम् अवलोक्यते। परञ्च ततः अग्रे गच्छतः ग्रहस्य सूर्येण सह यथा अन्तरमपचीयते, तथा ग्रहः क्षीणः विभाति। तेन सूर्यात् कालांशतुल्यान्तरे यदा त्रीणीति बिन्दौ ग्रहः आयाति, तदा रविप्रखरकरनिकरे भूवासिभिः क्रमशः त्रीणि चत्वारि पञ्चबिन्दुपर्यन्तं ग्रहः अस्तः भवति। तत्र यदा ग्रहः चत्वारि बिन्दुतः बिन्दुकतः भवति, तदा ग्रहः परमास्तः जायते। ततः अग्रे क्रमशः मार्गगत्यैव भ्रमन् ग्रहः यदा सूर्याद् अग्रे कालांशाधिकान्तरे पञ्चबिन्दौ याति, तदा अस्तङ्गतो ग्रहः प्रतीच्यां क्षितिजादुपरि ग्रहः दृश्यतां याति। एवं प्रकारेण मार्गगत्या अन्तरस्य उपचयत्वात् षट् सप्तबिन्दोः उत्तरोत्तरं ग्रहबिम्बं पुनः विपुलं जायते। अनेनैव क्रमेण वक्रग्रहस्य विपरीतज्ञेयं भवति। इदानीं विषयेऽस्मिन् मूलश्लोकः कः वर्तते? आदौ एव तत्र सर्वप्रथमं ग्रहाणाम् उदयास्तकालांशसाधनार्थं कः आयासः क्रियते तन्मया उपस्थाप्यते। यत् मूलश्लोकः पठितः वर्तते सूर्यसिद्धान्ते। यथा सूर्यास्तकालिकौ पश्चात् प्राच्याम् उदयकालिकौ दिवाच्चार्कग्रहौ कुर्यात् दृक्कर्माथ ग्रहस्य तु ततो लग्नान्तरप्राणाः कालांशाः षष्टिभाजिताः
प्रतीच्याम षड्भयुतयोस्तद्वल्लग्नान्तरासवः। अर्थात श्लोकार्थः वर्तते यत्र दिवा नाम अभीष्ट दिवसे अभीष्ट ग्रहस्य कालांश साधनार्थं पश्चात सूर्यास्त कालिकौ, पश्चात नाम पश्चिम दिशि, उदयास्त कालांश साधनार्थं सूर्यास्त कालिकौ किं वा प्राच्यां पूर्व दिशि उदयकालिकौ, अर्थात पश्चिम दिशि सूर्यास्त कालिकौ तथा च प्राग दिशि प्राच्यां उदयकालिकौ अर्कग्रहौ, अर्कग्रहौ नाम सूर्याभीष्टग्रहश्च सूर्यश्च अभीष्टग्रहश्च यस्य कालांशमानं साधनीयं वर्तते तौ द्वौ अपि सूर्याभीष्टग्रहौ कुर्यात्। एवं प्रकारेण स्वस्वकाले तु ग्रहस्य दृक्कर्म, आयनं दृक्कर्म, आक्षं दृक्कर्म च द्विविधं दृक्कर्म कुर्यात् आदौ इति। एवं प्रकारेण एवं कृते सति ग्रहबिम्बस्योदयास्तकाले स्फुटलग्नज्ञानं भवति। ततः ताभ्यां दृक्कर्म संस्कृतार्काभ्यां लग्नान्तरप्राणाः, अर्थात् दृक्कर्म संस्कृत ग्रहरूपलग्नात् सूर्यान्तं लग्नार्कान्तरवत् भोग्यासूनु न कस्याथ भुक्तासून अधिकस्य च इति त्रिप्रश्नोक्त त्रिप्रश्नाधिकारोक्त रीत्या ये असवः साधिताः ते असवः षष्टिभाजिताः, षष्टिभिः ते असवः भाजिताः तदा प्राच्यां दिशि कालांशाः भवन्ति, अभीष्टग्रहाभिप्रायिक कालांशाः प्राच्यां दिशि भवन्ति। एवमेव प्रकारेण षड्भयुतयोः, षड्भयुतयोः नाम षड् राशिभिः युतौ यौ दृक्कर्म संस्कृत उदयग्रहार्कौ, उदयकालिक दृक्कर्म संस्कृत ग्रहार्कौ यौ तयोः लग्नान्तरासवः, लग्नार्कान्तरासवः इव अन्तरासवः ये भवन्ति ते एव अन्तरासवः, अन्तरासवः तद्वत् नाम पूर्ववदेव, पूर्ववद् एव षष्टिभाजिताः, षष्टिभिः भाज्याः। तदा तु प्रतीच्यां नाम पश्चिमायां पश्चिमदिशि ग्रहाः ग्रहस्य कालांशाः भवन्ति इति स्पष्टार्थः वर्तते। इदानीं का उपपत्तिः वर्तते अस्य विधेः, किमर्थम् अयं विधिः अस्माभिः स्वीकृतः इत्येतस्मिन् अस्य ज्ञानार्थं सर्वादौ इदं विचार्यते यत् कालांशस्य निर्धारणं कथं केन प्रकारेण च क्रियते। तत्र पूर्वस्यां प्रतीच्यां वा सूर्याद् यावान् अन्तरितः ग्रहः दृश्यताम् अदृश्यतां वा गच्छति तावान् कालसम्बन्धिनः अंशाः एव कालांशाः कालांशपदेन उच्यन्ते। अर्थात् प्रतीच्यां सूर्यास्तानन्तरं यावता कालेन ग्रहबिम्बम् अस्तक्षितिजे गच्छति, दैनिकास्तक्षितिजे, अस्तक्षितिजे नाम तत्र दैनिकास्तत्वं जायते ग्रहस्य, किंच पूर्वस्यां दिशि ग्रहबिम्ब उदयदर्शनात् यावता कालेन रविरुदेति तत्कालस्य ये अंशाः सन्ति तस्य तस्य ग्रहस्य ते एव कालांशाः कथ्यन्ते। अतः तद्ज्ञानार्थं कालांशज्ञानार्थं तत्र प्राच्यां प्रातः सूर्योदयकालिकं किं वा प्रतीच्यां ग्रहार्कयोः सूर्यास्तकालिकं साधनं तु युक्तियुक्तमेव वर्तते, तदैव कालांशज्ञानं भवितुं शक्यते। परञ्च अत्र अवधेयोऽयं यत् आदौ ग्रहस्थानबिम्बयोरन्तरे ग्रहस्य ये शराः भवन्ति तस्य साधनमेव सर्वप्रथमम् अपेक्षितं वर्तते। पूर्वपाठेष्वपि भवद्भिः पठितमेव अस्ति यत् यत्र क्रान्तिवृत्ते सूर्यस्य स्थानं भवति तत्रैव तस्य बिम्बमपि दरीदृश्यते, यतोहि सूर्यः कदापि क्रान्तिवृत्तं न जहाति, अतः तत्र सूर्यस्य स्थानबिम्बयोर्मध्ये किमप्यन्तरं न भवति क्रान्तिवृत्ते। परञ्च अन्ये चन्द्रादयः ग्रहाः उपग्रहाः स्वस्वकक्षासु स्वस्वविमण्डलवृत्तेषु परिभ्रमन्ति, तेन तेषां बिम्बानि अपि स्वस्वविमण्डलेषु एव प्रचलितानि दृश्यन्ते, यतोहि ते स्वकीयविमण्डले भ्रमन्ति अतः तेषां बिम्बानि अपि स्वकीयविमण्डलवृत्ते एव भवन्ति। अतः तेषां क्रान्तिवृत्तीयस्थितिसाधनार्थं ग्रहबिम्बोपरि कदम्बप्रोतवृत्तकरणेन तत्क्रान्तिवृत्तेन सह यत्र सम्पातं करोति तत्र ग्रहस्थानं जायते। अर्थात् ग्रहबिम्बोपरि गतं कदम्बप्रोतवृत्तं यत्र क्रान्तिवृत्ते लगति
तदेव स्थानम ग्रहस्थानम भवति क्रांतिवृत्ते। अतः स्थानबिंबयोः अंतराले शरः तिष्ठति। तत्र यदा क्रांतिवृत्त ग्रहस्थानम यदा क्षितिजे लगति न तदा तद्बिंबं तत्र लगति। स्थानबिंबयोः मध्ये शरसंभवात् ग्रहशरवशात् क्षितिजादुन्नाम्यते नाम्यते च। एतस्मादेव ग्रहक्षितिजे बिंबसाधनार्थम् आदौ इति दृक्कर्म संस्कारः क्रियते। अतः अत्र ग्रह समप्रोतवृत्त संलग्न क्रांतिवृत्त प्रदेशस्य क्षितिजे बिंबोदयास्त समकाल एव उदयास्तौ इति दृक्कर्म संस्कृतः ग्रहः बिंबोदयास्त कालिकं लग्नं स्यात्। अतः बिंबोदयास्त लग्नार्काभ्यां ये अंतरासवः तत्काले कालवृत्ते ग्रहार्कान्तरासवः जायन्ते। तत्र यदि अहोरात्रासुभिः चक्रांशाः लभ्यन्ते चेत् ग्रहार्कान्तरासुभिः क इत्यनुपातेन कालवृत्ते कालांशाः आयन्ति। अर्थात् चक्रांशैः गुणितान्तरासवः चक्रकलाभिः भाजितः तदा लब्धिः भवति। तत्र सारल्येन वयं वक्तुं शक्नुमः यत् अन्तरासवः षष्टिभिर्भाजिताः तदा लब्धिः कालांशाः भवन्ति ग्रहस्य। तत्र भास्करोदयात् दृग्ग्रहार्को यावता कालेन प्राच्याम् उदेति तावतैव कालेन सषड्भार्कास्तात् सषड्भदृग्ग्रहः वारुण्यां प्रतिष्ठतीत्यतः प्रतीच्यां षड्भयुतयोस्तद्वल्लग्नान्तरासवः कालांशाः भवन्ति इति सुस्पष्टमेव वर्तते। इदानीम् अवान्तरश्लोकः विषयेऽस्मिन् कः वर्तते। तत्र उदयास्तयोः उपलब्धकालांशाः शास्त्रोक्तदृशा एकादशामरेज्यस्य तिथिसङ्ख्यार्कजस्य च अस्तांशा भूमिपुत्रस्य दशसप्ताधिकास्ततः। पश्चादस्तमयोऽष्टाभिरुदयः प्राङ्महत्तया प्रागस्त उदयः पश्चादल्पत्वाद्दशभिर्भृगोः। एवं बुधो द्वादशभिर्चतुर्दशभिरंशकैः वक्री शीघ्रगतिश्चार्कात् करोत्यस्तमयोदयौ। अत्र सरलार्थः वर्तते यत् अमरेज्यः नाम अमरपूजितः अर्थात् देवगुरुः बृहस्पतिः। तस्य अस्तांशाः नाम अस्तकालांशाः तत्तुल्य एव उदयकालांशाः च। अर्थात् अस्तोदयकालांशयोर्मध्ये किमप्यन्तरं न वर्तते बृहस्पतेः कृते। तत्र एकादशांशाः सूर्यसिद्धान्ते पठिताः सन्ति कालांशाः बृहस्पतेः। तथा च अर्कजस्य नाम शनैश्चरस्य च कालांशाः तिथिसङ्ख्या नाम पञ्चदशांशाः भवन्ति। एवमेव क्रमेऽस्मिन् भूमिपुत्रस्य नाम भौमस्य मङ्गलस्य उदयास्तकालांशाः दशसप्ताधिकास्ततः अर्थात् सप्तदश अंशाः भवन्ति। पुनः भृगोः नाम शुक्रस्य नीचासन्ने बिम्बमहत्वात् विपुलबिम्बत्वात् अष्टाभिरुदयः नाम अष्टभिरंशैः पश्चादस्तमयः प्रागुदयश्च भवति शुक्रस्य। तथा च उच्चासन्ने बिम्बस्य अल्पत्वात् दूरगतत्वात् दशभिरंशैः प्रागस्तः पश्चादुदयश्च भवति शुक्रबिम्बस्य। अर्थात् शुक्रस्य पूर्वोदयकालांशाः अष्टौ अंशाः, पूर्वास्तकालांशाः अपि अष्टौ अंशाः। एवं प्रकारेण वक्रिबुधः द्वादशभिः कालांशैः अर्कात् अर्थात् सूर्याद् यदा अन्तरितः भवति द्वादशांशतुल्यः तदा अस्तमयोदयौ करोति। तदा तस्य उदयः अस्तमनं च जायते। तथा च मार्गीबुधः शीघ्रगतिकः बुधः अर्कात् चतुर्दशभिरंशकैः अर्थात् चतुर्दशांशैः कालांशैः यदा अन्तरितः जायते तदा तस्य उदयः अस्तमनं च भवति आकाशे प्रत्यक्षतया। वस्तुतः वक्रगतेः बुधस्य यदा द्वादशकालांशाः भवन्ति तदा सूर्याद् अधिकस्य पश्चादस्तमनं जायते। तथा च सूर्यादूनस्य सूर्याद् न्यूनस्य प्रागुदयः भवति। मार्गगतेः बुधस्य च यदा कालांशाः चतुर्दशमिताः भवन्ति तदा सूर्यादूनस्य प्रागस्तमनं सूर्यादधिकस्य पश्चादुदयश्च जायते। इदानीमप्यत्र शङ्का इदम् उत्पद्यते यत्र यत् वक्रगत्योः बुधशुक्रयोरेव किमर्थं कालांशाः भिन्नाः कथिताः, न तु भौमस्य गुरोः शनेः वा अन्येषां, किमर्थं न एतेषां कालांशेषु भिन्नत्वं दृश्यते। तत्र वस्तुतः
लघुबिंबमाने रविकिरणमानमधिकः प्रभावो महद्बिंबमाने चाल्प प्रभावः इति तु स्पष्टमेव वर्तते। एतस्मादेव उच्चासन्ने ग्रहबिंबस्याल्पत्वात् कालांशाः अधिकाः, नीचे च ग्रहबिंबानां विपुलत्वात् भूमेः आसन्नत्वात् तत्र कालांशाः अल्पाः भवितुम् अर्हन्ति। परंच लघुबिंबत्वात् कुजगुरुशनीनामुच्चनीचयोरपि कालांशे भेदाभावमेवावलोक्य अस्माकमाचार्यैः स्वस्वग्रन्थेषु तेषाम् उदयास्ते च एका एव कालांशाः उक्ताः, तत्र तेषां कालांशयोर्माने किमप्यन्तरं न दृष्टम्, अतः न उक्तं स्वस्वग्रन्थे। किं वा बुधशुक्रयोः बिंबयोः विपुलत्वात् तयोः वक्रत्वे नीचासन्ने द्विहीनाः कालांशाः युक्तियुक्तमेव वर्तते। इदानीं सूर्यसिद्धान्तोक्ताः ये कालांशाः सन्ति ते कालांशाः सारणीमाध्यमेन प्रस्तूयन्ते, यथा चन्द्रस्य द्वादशांशाः, भौमस्य सप्तदशांशाः, बुधस्य चतुर्दशांशाः, यदा वक्रीगतिकः बुधः भवति तदा द्वादशांशाः, बृहस्पतेः एकादशांशाः, शुक्रस्य दशांशाः, वक्रिशुक्रस्य अष्टौ अंशाः तथा च शनेः पञ्चदशांशाः। अत्र विशेषेण कालांशज्ञानस्य आवश्यकता इदानीं प्रस्तूयते। ये ग्रहाणां कालांशाः सूर्यसिद्धान्ते प्रतिपादिताः सन्ति तेभ्यः यदि इष्टग्रहस्य इष्टकालांशाः न्यूनाः तदा तस्मिन् काले ग्रहास्तमनमेव, किं वा ग्रहेष्टकालांशाः यदि पठितकालांशेभ्यो अधिकाः भवन्ति तदा सूर्येण सह अन्तरस्य आधिक्य तत्र तस्य ग्रहस्य दृश्यत्वम् आकाशे प्रत्यक्षमेव ज्ञेयम् अस्माभिः। यथोक्तम् अष्टादशशताभ्यस्तादृश्यांशाः स्वोदयासुभिः विभज्य लब्धाः क्षेत्रांशास्तैर्दृश्यादृश्यताथवा, अर्थात् व्याख्यारूपेण वर्तते अत्र यत् एभ्योऽधिकैः नाम एते ये पठिताः कालांशाः सन्ति ग्रहाणां, यदि तेभ्यः अधिकैः इष्टकालांशैः स्वचराः ग्रहा खचराः नाम ग्रहाः लोके दृश्याः भवन्ति, तथा च न्यूनैरदर्शना एवं पठितकालांशेभ्यः अल्पैः इष्टकालांशैः भानुभाग्रस्तमूर्तयः, अर्थात् भानोः सूर्यस्य रश्मिभिः ग्रस्ताः मूर्तयः नाम ग्रहबिम्बानि, येषां ते तत् एवं भूताः खचराः लोके अदर्शना नास्ति दर्शनं येषाम्, अर्थात् यदा तेषाम् अदर्शनं जायते खगोले तेषां दर्शनं न जायते, एवं विधाः अदृश्याः भवन्ति ग्रहाः। अत्र उदाहरणमाध्यमेन अस्य प्रस्तुतीकरणम् इदानीं क्रियते। तत्र सूर्योदयात् पूर्वं यस्मिन् समये कोऽपि ग्रहः यदा पूर्वक्षितिजे समायाति तदैव तस्योदयः किं वा सूर्योदयः ग्रहोदयोर्मध्ये एव कालांशाः भवन्ति। यथा हि यदा यदा गुरुसूर्ययोः मध्ये एकादशांशात्मकमन्तरं भवति तदा गुरोः उदयास्तौ भविष्यति, एवमेव सर्वेषामपि ग्रहाणाम् उदयास्तौ भवतः। तत्र सर्वेषामपि आचार्याणां कालांशनिर्धारणे वैमत्यं दरीदृश्यते। स्वस्वकालानुरोधेन आचार्येभ्यः स्वकीयग्रन्थेषु कालांशमानानि पठितानि, अतः विभिन्नानां ग्रन्थानामाधारेण कालांशमानमिदानीं सारिण्यामस्यां प्रतिपाद्यन्ते। तत्र मूलसूर्यसिद्धान्तानुसारेण तथा च वर्तमानसूर्यब्रह्मसोमसिद्धान्तानुसारेण प्रथमार्यसिद्धान्तानुसारेण ब्रह्मगुप्तानुसारेण करणकुतूहलानुसारेण द्वितीयार्यसिद्धान्तानुसारेण करणप्रकाशग्रन्थे ग्रहलाघवे केरोपन्तिमतानुसारेण तथा च पाश्चात्यमते टोल्मीमतेन ग्रहाणां ये कालांशाः पठिताः सन्ति तेषां मानानि अस्यां सारिण्यां वर्णितानि सन्ति। यथा अत्र प्रदर्श्यते यत् चन्द्रस्य कालांशाः सर्वैरेव समानेव स्वीकृताः, तथा च एवमेव भौमकालांशाः अपि प्राचीनमतानुसारेण समान एव, परन्तु टोल्मी मते तत्र परिवर्तनं दृश्यते। एवमेव बुधस्य कालांशविषये तेषु महदन्तरं परिवर्तनं च आचार्याणां मते स्वस्वकालानुरोधेन अत्र दरीदृश्यते। एवमेव प्रकारेण समेषामपि ग्रहाणाम् अत्र कालांशाः अस्यां सारिण्यां वर्णितानि सन्ति मानानि, अर्थात् एवं सारांशरूपेण वयम् अस्य पाठस्य वक्तुं शक्नुमः यद् ग्रहाणाम् उदयास्तव्यवस्थायां मया पूर्वमेवास्य कारणत्वेन त्रीणि कारणानि आदावेव उक्तानि।
तत्र ग्रहणम उदयास्तम क्षितिजानुरोधेन जायते ज्योतिर्दृग्दोषकारणेन जायते तथा च कालांशांतरेणापि जायते। तत्र सूर्यादल्पगतिकाः ये ग्रहाः सन्ति कुज गुरु शनैश्चराः ते यदि मार्गिणः वक्रिणः वा जायन्ते यदा सूर्याद् अग्रे भवन्ति तदा तेषां गतीनां अल्पत्वाद् अनुदिनं सूर्येण सह अन्तरस्य ह्रासदिनान्ते च स्वकालांशल्पान्तरे पश्चिमदिशि अस्तमनं भवितुम् अर्हति। ते च अस्तमनाद् यदा सूर्यात् पृष्ठगताः भवन्ति तदा अधिकगतेः सूर्यात् तेषाम् अनुदिनम् अन्तरस्य पुनः उपचयत्वात् वर्धनत्वात् कालांशाभ्यधिके अन्तरे जाते सति सूर्योदयात् प्रागेव पूर्वदिशि पूर्वस्यां दिशि सूर्योदय कालात् प्रागेव तेषाम् उदयः पूर्व आकाशे दृश्यते। किं वा वक्रिणौ बुधशुक्रौ यदा सूर्यादग्रगतौ भवतः तदा वक्रत्वेन अनुदिनमन्तरस्य अपचयत्वात् तत्र कालांशाल्पे अन्तरे तयोः प्रतीच्यामस्तमनं जायते तथा च प्रागुदयः प्राक्षितिजे तेषां दर्शनं पुनः जायते। एवं प्रकारेण अस्माकं ज्योतिर्विद्भिः प्रत्येकस्यापि ग्रहस्य नैरन्तररूपेण वेधं कृत्वा वेदयन्त्राणां साहाय्येन तेषां निरन्तरवेधकार्यं कृत्वा ते सूर्यसान्निध्यवशात् यदा ग्रहाः अस्तङ्गताः किं च अस्तानन्तरं स्वस्वगत्यानुपातेन च यदा ते पुनः उदिताः जायन्ते तत्कालसम्बन्धिनः ये अंशाः कालांशाः ते भवन्ति तथा च ते कालांशाः प्रत्यक्षदर्शनेन वेदेन आचार्येभ्यः स्वकीयग्रन्थेषु निरूपिताः। परं च इदमस्माभिः ज्ञेयं यदेते कालांशाः अपि विवादास्पदाः किमर्थं चेत् लघुबिम्बे रविकिरणानाम् अधिकः प्रभावः भवति पुनः मद्बिम्बे चाल्पः महद्बिम्बे च अल्पः प्रभावः भवति। अतः उच्चासन्ने ग्रहबिम्बस्य अल्पत्वात् कालांशाः अधिकाः नीचासन्ने च ग्रहबिम्बस्य विपुलत्वात् कालांशाः अल्पाः भवितुमर्हन्ति। एवं प्रकारेण कालांशानां माने यत् परिवर्तनं दृश्यते यद् महद्बिम्बाकारग्रहाणां लघुबिम्बाकारग्रहाणां च मध्ये यदन्तरं दृश्यते तस्य कारणमपि सुस्पष्टमेव वर्तते। परं च कुजगुरुशनीनाम् अतिलघुबिम्बत्वात् नीचोच्चयोः समाना एव कालांशाः प्रतिपादितः अतः तत्र तेषां कालांशानां माने उच्चनीचवशात् किमप्यन्तरं न आयाति इति प्रत्यक्षतया खगोले दृष्ट्वा तेषां कालांशनिर्धारणम् अस्माकम् आचार्यैः स्वकीयग्रन्थेषु कृतम्। इत्येवं प्रकारेण कालांशसम्बन्धितं ज्ञानं सम्यक्तया अस्माभिः जातम् इत्येवमुक्त्वैव विरमामि। धन्यवादः।